सर्वभूता यदा देवी भुक्तिमुक्तिप्रदायिनी त्वं स्तुता स्तुतयेका वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य कृति संस्थिते स्वर्गापवर्गदे देवी ारायणि नमोस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरदौ शक्ते नारायणि नमोस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्रयम्बगे गौरी नारायणि न ना भूस्तु ते दृष्टिस्थिति शङ्कर जय जय शङ्कर हर हर शङ्कर जय जय शङ्कर हर था हर शङ्कर जय जय शङ्कर हर हर शङ्कर हर हर शङ्कर जय जय शङ्कर हर हर शङ्कर जय जय शङ्कर जय जय शङ्कर हर हर शङ्कर जय जय शङ्कर